ఓం శ్రీమాత్రే నమః. దేవీ నారాయణ్యం దశకం 28. ఆలాహలాఖ్యానసురాన్ పురాతు నిజఘ్నతుర్విష్ణుహరౌ రణాస్తే స్వేనైవ వీర్యేణ జయౌ యమేవం తౌ మోహితౌ దర్పమవాపతుశ్చ తతో విధిస్తౌ తరువద్విచేష్టౌ తేజో విహీనౌ అభివీక్ష్య భీతః निमीलिताक्षः सकलं विचिन्त्य जानान् सुतान् दक्षमुखानुवाच पुत्रा हरिं पश्यत धूर्जटिं च यौनष्टशक्तिः खलु शक्तिकोपात् ततो जगद्भारयुतोऽस्मि यूयं शक्तिं तपोभिः कुरुतः प्रसन्नां शक्तेः प्रसादेन हि पूर्ववत्तौ स्यातां यशो वृद्धिरनेन वः स्यात् शक्तिश्च यत्रावतरत्यमोघम् एतत्कुलं याति कृतार्थतां च शक्तेः कटाक्षैर्जगतोऽस्तु भद्रम् एवं निशम्याशु हिमाद्रिमेत्या दक्षाधयोध्यानजपादिभिस्त्वाम् आराध्य भक्त्याब्धशतानि निन्युः दृष्टा पुरस्तैस्तु सुता त्वमाता भीत्यालमर्त्या च हितं ददामि गौरी च लक्ष्मीश्च ममैव शक्ति तेषां भवे प्राग्हरये च दत्ते तौ शक्तिसाहायत्य एव दैत्यान् निजघ्नतुः सत्यमिदं दुताभ्यां हा विस्मृतां शक्त्यवमानदोषात् विनष्टशक्तिः खलु तावभूतां तौ पूर्ववत्स्तामिह शक्तिरेका जायेद्दक्षस्य कुले मदीया क्षीराब्धितोऽन्या च पुरारिराध्यां गृह्णन्तु पश्चादितरां च विष्णुः सर्वेष्वशक्तिं परिपूज्य माया बीजादिमन्त्रान् विधिवज्जपन्तः विराट् स्वरूपं मम रूपमेतत् सच्चित्स्वरूपं च सदा स्मरेत प्रयाततुष्टा जगतां शुभं स्यात् एवं त्वमाभाष्य तिरोदधाधा कारुण्यतस्ते गिरिशो हरिश्च शक्तावभूतां निजकर्म कर्तुं मातः कटाक्षा मयि ते पतन्तु मास्तु मे शक्त्यवनाम पापं सर्वान् स्वधर्मान् करवाण्यभीतो भद्रं मम स्यातु सततं नमस्ते सर्वमङ्गलमाङ्गल्ये शिवे